संस्कृत ईपीजी पाठशालायां अहं सर्वेषां स्वागतं करोमि। मम परिचयो विद्यते। सर्वप्रथमं मम नाम रमाकांत पांडेयः। मम कार्यक्षेत्रं काशी हिंदू विश्वविद्यालयस्य व्याकरण विभागः। तत्र सहायकाचार्यपदे नियुक्तोऽस्मि। व्याकरण शास्त्रम् अहं अध्यापयामि। साम्प्रतं कार्यशालायां पाठयितुं अहं तत्र प्रवृत्तोऽस्मि। इयं कक्षा अत्यन्तं तावत् समीचीना कक्षा वर्तते। कस्मिन् विषये अस्माभिः अध्येयं, कस्मिन् विषये तावत् अस्माभिः अभ्यासः कर्तव्यः, पाठः पठितव्यः इत्यत्र विषयः अस्माभिः तावत् निश्चितः। निश्चिते अस्मिन् विषये तत्र अध्ययनम् अस्माभिः अस्यां कक्षायां करणीयं। तत्र शाब्दिकी सृष्टिः इति वैयाकरणानां तावत् सिद्धान्तः। वैयाकरणाः शाब्दिकीं सृष्टिम् अर्थात्मिकाञ्च सृष्टिं तावत् अङ्गीकुर्वन्ति। किन्तु कथं तत्र शाब्दिकीं सृष्टिं ते अङ्गीकुर्वन्ति इत्यत्र विचारः तावत् कर्तव्यः। अस्मिन् विचारप्रसङ्गे वयमत्र उपस्थिताः। विशेषरूपेण इदम् अवश्यं तावत् ध्येयमस्माभिः यत् शब्दस्तावदस्माकं प्रमाणभूतं प्राणभूतञ्च तत्त्वं वर्तते इति। शब्दमन्तरा प्रवाहः तावन्न प्रचलति। तर्हि यः शब्दः सः एव अस्माकं कृते प्राणभूतः। स च शब्दः कः इत्यत्र पूर्वकक्षायां विचारस्तावत् कृतः। किन्तु अत्र स्वीकृतः यः शब्दस्वरूपः, यस्य प्रतिज्ञा तावत् भर्तृहरिः कृतवान्। भर्तृहरिः शब्दस्वरूपं प्रतिज्ञाय तदनन्तरं सृष्टेः कारणानि, सृष्टेः यत् कारणं तत् कारणं तावत् वर्णयितुं प्रवृत्तः। तेन किञ्च विशेषरूपेण इदं वक्तुं शक्यं यत् विश्वसृष्टेः मूलभूतं तत्त्वं किमस्ति, विश्वसृष्टेः मूलं किमस्ति, तन्मूलं तावत् अन्वेष्टुं सर्वेपि दार्शनिकाः प्रवृत्ताः सन्ति यत् विश्वसृष्टेः मूलतत्त्वं किमस्ति। तत् मूलतत्त्वस्य अन्वेषणाय प्रवृत्तानां दार्शनिकानां मध्ये वैयाकरणोऽपि कश्चित् दार्शनिकः मूलतत्त्वम् अन्वेषणार्थं तावत् प्रवृत्तो वर्तते। तत्र वैयाकरणः कथयति शब्दसृष्टेः विश्वसृष्टेः मूलं तावत् शब्दः। ओम् इत्याकारकः यः शब्दः, स एव शब्दः अस्फोटात्मकः परावाक्स्वरूपः, स एव शब्दः सृष्टेः तावत् मूलं वर्तते इति। तर्हि तदर्थं मूलं प्रमाणयितुं श्रुतीनाम् उपन्यासः तत्र वैयाकरणैः क्रियते। वागेव विश्वा भुवनानि जग्गे इत्यादि बहव्यः श्रुतयः तावत् सन्ति यासां प्रामाण्यं सृष्टौ विश्वसृष्टौ, शाब्दिकीया विश्वसृष्टिः तस्यां सृष्टौ प्रामाण्यं तावत् प्राप्तं भवति। सर्वप्रथमं विचारक्रमे यदा वयं गच्छामः तदा एकं पद्यं, यत् पद्यं कौण्डभट्टेन तावत् प्रोक्तं दर्शनग्रन्थस्य निरूपणप्रसङ्गे निरूपणस्य आदौ, तत् पद्यं तावदवश्यम् अस्माभिः द्रष्टव्यं। तेनैव विवरणेन विश्वसृष्टेः शाब्दिकसृष्टेः यद्मूलं तावद्भवति तद्मूलं प्राप्तं भवति। तैर् उच्यते श्रीलक्ष्मीरमणं नौमि गौरीरमणरूपिणम्
अस्फोट रूपम यतः सर्वम तस्मात् एतत् विवर्तते। तर्हि तैः सृष्टेः तावत् कारणं किमपि निरूपितम्। श्री लक्ष्मी रमणं नवमी गौरी रमण रूपिणं अस्फोट रूपं यतः सर्वं तस्मादेतद् विवर्तते इति क्रमे द्वितीयं यद् वाक्यमस्ति ते अस्फोट रूपं यत् शब्दं अस्फोट रूपं यतः सर्वं तस्मादेतद् विवर्तते यद् वाक्यं तैः उक्तं तस्मिन् वाक्ये अस्फोट रूपम् इति यस्मात् अस्फोट रूपम् शब्दं विवर्तते तादृशं लक्ष्मी रमणं गौरी रमणं च अहं नौमि तैरुच्यते। श्री लक्ष्मी रमणं नौमि गौरी रमण रूपिणं अस्फोट रूपम् यतः सर्वं तस्मात् एतद् विवर्तते इति क्रमे तैः अस्फोट रूपम् सर्वमपि जगत् यस्मात् विवर्तते तत् सर्वं जगदोपादानभूतं कारणतत्त्वं श्रीलक्ष्मी रमणं गौरी रमणं च अहं नौमि इति पद्यस्य विवरणावसरे तैः अस्फोट रूपम् इति सर्वं अस्फोट रूपं। तर्हि अस्फोट रूपम् इति कथनेन शाब्दिकी सृष्टिः स्पष्टतया आगच्छति। तर्हि अस्फोटेन कस्य ग्रहणं भवति शब्दस्य अस्फुटति अर्थः यस्मात् असौ अस्फोटः अस्फुट्यते ध्वनिना अभिव्यज्यते येन असौ अस्फोटः अर्थप्रत्यायकश्च शब्दः रूप्यते बोध्यते यः सः यत् तद्वा रूपम् अस्फोटञ्च रूपञ्च अनयोः समाहारः स्फोटरूपम्। तर्हि रूप्यते बोध्यते यत् तद्रूपम् अर्थः अस्फुट्यते ध्वनिना अभिव्यज्यते येन असौ अस्फोटः शब्दः। तर्हि अस्फोटरूपम् अर्थरूपं च इति यस्माद् विवर्तते एतद् अस्फोटस्वरूपं जगत् अर्थस्वरूपं च जगत् यस्माद् विवर्तते तादृशं गौरीरमणम् अहं नौमि। तैः सुस्पष्टतया वैयाकरणभूषणसारग्रन्थकारैः शाब्दिकी सृष्टिः तैः उपस्थापिता। तर्हि कथनस्य अयमभिप्रायः यत् अस्फोटञ्च रूपञ्च अस्फोटम् अस्फुट्यते अनेनेति स्फोटः स्फोटश्च रूप्यते असौ इति रूपः रूपश्च अनयो समाहारः स्फोटरूपम्। तर्हि शब्दात्मिका सृष्टिः अस्फोटात्मिका सृष्टिः विवर्तते किञ्च रूपात्मिका रूपशब्देन अर्थस्य ग्रहणं भवति अर्थात्मिका च सृष्टिः विवर्तते। तर्हि शब्दात्मिका अर्थात्मिका च सृष्टिः यस्माद् विवर्तते तादृशं परमात्मानं नौमि इति कृत्वा तत्र शाब्दिकी सृष्टिः शब्दात्मिका सृष्टिः तावत् सिद्धा भवति। सर्वप्रथमं तत्र प्रामाण्यमपेक्षितं भवति अस्फोटरूपं यतः सर्वं जगदेतद् विवर्तते। श्री गौरी रमणं नौमि लक्ष्मी रमण रूपिणम् अस्फोटरूपं यतः सर्वं जगदेतद् विवर्तते इति पद्यं वर्तते। तर्हि अस्फोटरूपं यतः सर्वं जगदेतद् विवर्तते इति कृत्वा सम्पूर्णमपि सर्वमपि जगत् अस्फोटात्मकं रूपात्मकं नामरूपात्मकं च इदं सर्वं जगत् यस्मात् विवर्तते स एव तावदस्माकं सृष्टेः मूलतत्त्वं। सर्वप्रथमं तत्र प्रामाण्यं किमस्ति यत् नामात्मकमपि जगत् यस्माद् विवर्तते रूपात्मकमपि जगत् यस्माद् विवर्तते इत्यत्र किं प्रमाणं। तत्र प्रमाणं वर्तते श्रुतेः प्रामाण्यं वर्तते श्रुतिः अस्मान् प्रमाणयति यत् नामरूपे व्याकरवाणी। तर्हि नामरूपे व्याकरवाणी इति कथनेन तस्य नामात्मकस्य जगतः अर्थात्मकस्य जगतः
मूलभूतं तावत् कारणं शब्द तत्त्वं ओम इत्याकारकं तच्छरूपं परावाक तत्त्वं एव नामात्मकं जगत्प्रति रूपात्मकं जगत्प्रति तावत् कारणं भवति शब्द तत्त्वात्मकात् ब्रह्मणा इयं शब्दात्मिकार्थात्मिका च सृष्टिः तावत् विवर्तते इति अस्माकं वैयाकरणानां तावत् सिद्धान्तः शाब्दिकी सृष्टिः तावत् अस्फोटेन तावत् आगच्छति अस्फोटेन परावाक् स्वरूपः यः स्फोटः तस्माद् अस्फोटेन तावत् शाब्दिकी सृष्टिः तावत् भवति अतीव तावत् ऋग्मन्त्रे आगच्छति चत्वारि शृङ्गाः त्रयोस्य पादाः द्वे शीर्षे सप्तहस्तासुवस्य त्रिधा बद्धो वृषभोरोरवीति महोदेवो मर्त्यान् आविवेश अयम् ऋग्मन्त्रः ऋग्मन्त्रे नामात्मकस्य जगतः अर्थात्मकस्य जगतः वैशद्येन तावद् वर्णनम् तस्य जगतः यद् मूलकारणं तस्य मूलकारणस्य परावाक्तत्वस्य वैशद्येन विवरणं तावत् प्राप्तं भवति तस्मात् इदम् अवश्यम् अभ्युपेयम् यत् भर्तृहरिणा यत् किमपि प्रतिपादितं कौण्डभट्टेन यत् किमपि सृष्टिं प्रति प्रतिपादितं प्रतिज्ञातं यत् मङ्गलाचरणे तत् न केवलं दिङ्मात्रं तस्य सर्वस्यापि विस्तृतं विवेचनम् अस्माकं सिद्धान्ते बहुत्र बहुधा तावत् प्राप्तं भवति अत्र चत्वारि शृङ्गाः त्रयोस्य पादाः तस्यैव परावाक्तत्वस्य तत्र क्रमशः तावत् विस्तारः कथं भवति तस्य विस्तारस्य तावत् वर्णनं ऋग्वेदे आगतं वर्तते चत्वारि शृङ्गाः कश्चन एवं भूतः शब्दः वर्तते एवं भूतं तावत् वाक्तत्वं वर्तते समग्रस्यापि विश्वस्य जगतः तावत् उपादान कारणीभूतं तत्त्वं वर्तते यस्य प्रतिपादनं श्रुतिः करोति वागेव विश्व भुवनानि जग्ये इत्यादि तस्यैव उपादान कारणीभूतस्य वाक्तत्वस्य कथं तावत् तेन तस्माद्वा विस्तारः भवति तस्य तावत् निर्देशः तावत् प्राप्तो भवति कश्चन अत्यन्तं विशालः विशालकायः अत्यन्तं विस्तृतः सूक्ष्मात् तस्य विस्तारः जातः तादृशः तावत् शब्दः विद्यते अद्भुतः सः शब्दः वर्तते इति तत्र अद्भुतत्वमस्ति इति तस्य चत्वारि शृङ्गाः चत्वारि शृङ्गाणि सन्ति इति तर्हि नामाख्यात उपसर्गनिपाताः सृष्टिक्रमः नामाख्यात उपसर्गनिपाताः इति तत्र विस्तारः तस्यैव वाक्तत्वस्य विस्तारः नाम नामात्मकं प्रातिपदिकात्मकं तावत् स्वरूपं विभर्ति एवम् आख्यातात्मकं स्वरूपं तदेव तत्त्वं विभर्ति उपसर्गात्मकम् इति व्यवहारस्वरूपं विभर्ति तस्यैव कदाचिन्नाम निपात इति भवति एवं क्रमेण सर्वत्रापि शब्दात्मिकायां सृष्टौ क्वचित् तस्य व्यवहारः प्रातिपदिकेन क्वचित् तस्य व्यवहारः आख्यातेन क्वचित् तस्य व्यवहारः उपसर्गेण क्वचित् तस्य व्यवहारः निपातेन उपलक्षणतया अन्येनापि केनचित् शब्देन एतस्य व्यवहारः भवति एवं रीत्या वीचीतरङ्गन्यायेन यथा तरङ्गात् तरङ्गान्तरं जायते तथैव शब्दात् शब्दान्तरं जायते इति कृत्वा तत्र वैयाकरणानां निकाये वैयाकरणानां सिद्धान्ते शाब्दिकी सृष्टिः तावत् अत्यन्तं प्रथिता विद्यते इति एवं क्रमे पुनः तावत् कथयति न केवलम् एतादृशं
केवलं तत्तद् व्यवहार दिशा नामना व्यवहारः आख्यातेन व्यवहारः तस्यैव शब्दब्रह्मणा उपसर्गेण व्यवहारः निपातेन व्यवहारः तस्यैव शब्दब्रह्मणा केवलं इत्येव नहि अपितु त्रयो अष्टपादाः तस्य परावाक्तत्वस्य अद्भुतं स्वरूपं तस्य त्रयः पादाः सन्ति भूत भविष्य वर्तमान काला इति तस्यैव शब्दब्रह्मणः कालाः तादृशीमेव कालशक्तिं यद् उपाधिवशात् यथा आकाशः नानारूपं विभर्ति औपाधिकं रूपं तथैव अयमपि कालः भूतत्वं भविष्यत्वं वर्तमानत्वरूपम् उपाधिम् आश्रित्य अन्यगतमपि उपाधिं च आश्रित्य नानारूपम् अयं कालः विभर्ति तादृशीं कालशक्तिम् आश्रित्य सा एव कालशक्तिः अनिर्वाच्या कालशक्तिः अविद्यास्थानापन्ना इयं कालशक्तिः तादृशीम् अनादिं कालशक्तिं च धृत्वा अयं शब्दः तत्त्वस्वरूपः अयं शब्दः निरुपाधिकः अयं शब्दः तावत् सृष्टिं विरचयति सृष्टिरूपेण तावद् आत्मानं धारयति एवं क्रमेण त्रिधाबद्धः सप्तहस्तासु अस्य त्रिधाबद्धः कुत्र कुत्र कण्ठे उरसि मूर्ध्नि इत्यत्र त्रिधाबद्धः सशब्दः बौद्धः बुद्धिस्थः शब्दः आन्तरः तावत् शब्दः परावाक्स्वरूपः शब्दः यत्र कश्चन भेदः तावत् न दृश्यमानः एवं भूतः शब्दः तत्र कंठे कदाचित् ध्वनिं प्राप्य कंठ ताल्वाद्य विघात भूतं ध्वनिं संप्राप्य कंठे तावत् आगच्छति कंठे तावत् बद्धो भवति यथा शिक्षाकारः क्रमं वदति आत्मा बुद्ध्या समेत्यर्थान् मनो जुङ्क्ते विवक्षया मनः कायाग्निमाहन्ति सप्रेरयति मारुतम् अयं क्रमः शिक्षाकारः भगवान् पाणिनिः अपि अमुं क्रमं तावद् वदति तर्हि आत्मा बुद्ध्या समेत्यर्थान् तर्हि आत्मा इत्यस्य अर्थः अन्तःकरणम् अन्तःकरणं वर्तते तर्हि अन्तःकरणस्य योजना बुद्ध्या सह भवति यदा बुद्धि अन्तःकरणयोः सम्मेलनं भवति समीकरणं भवति एकीकरणं भवति तदा आत्मा बुद्ध्या समेत्य एकीभूय किं समेत्य अर्थान् कस्मिन्नर्थे कः प्रयोक्तव्यः अर्थात्मिका सृष्टिः यदि अर्थपदेन शब्दस्य ग्रहणं तर्हि शब्दात्मिका सृष्टिः तर्हि कस्मिन्नर्थे तस्य शब्दस्य प्रवेशः कर्तव्यः कस्मिन्नर्थे अयं शब्दः प्रयोक्तव्यः इति विवक्षया अर्थविवक्षया अर्थज्ञानेच्छया अर्थबोधनेच्छया यदि मनः तावत् युङ्क्ते आत्मा बुद्ध्या अर्थान् समेत्य अन्तःकरणसम्बलित बुद्धौ अर्थान् समेत्य यदि मनः विवक्षया तावद् युङ्क्ते तर्हि तदेव मनः कायाग्निम् आहन्ति मनः कायाग्निम् आहन्ति कायाग्निम् आदौ शरीरे प्रविष्टः यः अग्निः तमग्निं तावद् मनः अन्तःकरणं हन्ति मनः कायाग्निम् आहन्ति सप्रेरयति सः कायाग्निः आहतः कायाग्निः मनसा तावद् आहतः कायाग्निः मारुतं तावत् प्रेरयति सैव वायुः आहत् कायाग्निना प्रेरितः वायुः किं करोति वर्णान् जनयति तेन वायुना तावत् यः ध्वनिः अभिव्यक्तः तद्ध्वनिरूषितः शब्दः कण्ठे तावत् बद्धः भवति
स्थूल तमम रूपम तावत धारयति एवं रीत्या उरसी उरस्यः सः भवति सः शब्दः उरस्यः भवति कंठ्यः भवति मूर्धनि तावत् आगच्छति यदा शब्दः मूर्धनि आगच्छति किंतु निर्गमनस्य अस्थानाभावात् पुनः प्रत्यावर्त्य मुखात् निर्गच्छति यन् मुखान् निर्गच्छति जस्मिन् नर्थे तावन् निर्गच्छति सः शब्दः अत्यन्तं स्थूलतमः ध्वनिना तावत् रूषितः वर्तते व्यवहारे तावत् आगतः तादृशव्यवहारिकः सः शब्दः यः आगतः शब्देन तावदागतः तर्हि वीचीतरङ्गन्यायेन तत्र शब्दात्मिकाश्र एवं क्रमेण शब्दानां ध्वन्यात्मकध्वनिरूषितानां शब्दानां ध्वनिगतं क्रमं सम्प्राप्य पूर्वापरीभावञ्च सम्प्राप्य जगति तावत् व्यवहारकक्षौ आगच्छति व्यवहारपथि आगच्छति इति कृत्वा व्यवहारिकी इयं सृष्टिः शाब्दिकी तावत् भवति नामरूपे व्याकरवाणी इत्यादि प्रामाण्यात् श्रुतेः प्रामाण्यात् किञ्च चत्वारि श्रृङ्गाः त्रयः अस्तपादाः सप्तहस्तास् अस्य तादृशस्य वाक्तत्वस्य सप्तहस्तानि सन्ति इति सप्तभिः करैः तावत् अयं शब्दः युक्तः महान् देवः अयं वर्तते येन देवेन तावत् इयं सृष्टिः तावत् प्रादुर्भवति सः देवः महान् वर्तते सप्तानि हस्तानि तस्य वर्तन्ते तत्र सप्त हस्तानि कानि सन्ति तदा वक्तव्यं यत् सप्तविभक्तयः प्रथमाविभक्तितः सप्तमी विभक्तिं यावत् या शाब्दिकी प्रक्रिया विद्यते यस्याः प्रक्रियायाः तावत् वर्णनं शब्दतः आगच्छति सा प्रक्रिया तावत् तस्मादेव ब्रह्मणः तस्मादेव परावाक् तत्वात् इयं प्रक्रिया आगच्छति एवं क्रमेण सुवौजसित् प्रथमा अमौर्षसित् द्वितीया एवं क्रमेण प्रथमा द्वितीया तृतीया चतुर्थी पञ्चमी षष्ठी सप्तमीति सप्तविभक्तयः तस्यैव शब्दस्य तावत् सप्तविभक्तयः करत्वेन तावद् इमाः विभक्तयः कल्पिताः सन्ति तर्हि सप्तहस्तासोऽस्य एवं भूतः वृषभः किं करोति एतावान् महान् वृषभः अत्यन्तविशालकायः अयं वृषभः शब्दस्य अपरन्नाम वृषभः वेदे यस्य शब्दः अस्माभिः व्यवहारः क्रियते तस्यैव वेदे तस्यैव शब्दस्य स्थाने वृषभशब्दस्य प्रयोगः तावद् मिलति तर्हि यथा शब्दः शाब्दिकीं सृष्टिं तावद् वर्षति शाब्दिकीं सृष्टिं तावत् करोति तथैव वृषभः तावत् वर्षणात् वृषभः शब्दानां वीचितरङ्गन्यायेन शब्दानां वर्षणं तावद् भवति तस्मादेव शब्दस्य वर्षणादेव शब्दस्य स्थाने वेदे तावत् वृषभशब्दस्य प्रयोगः तावत् प्राप्यते तर्हि सः वृषभः यः शब्दात्मकः वृषभः अमृतवर्षनात् आनन्दवर्षनात् सृष्टिकरणात् तस्य वृषभत्वं शब्दस्य एवं भूतः वृषभस्वरूपः शब्दः किं करोति तदा स्वयमेव ऋग्वेदः प्रतिपादयति रोरवीति रोरवीति इति विवरणावसरे भाष्यकारः वदति रौतिः शब्दकर्मा अर्थात् शब्दं करोति रोरवीति इत्यस्य विवरणं शब्दं करोति तर्हि वृषभः शब्दं करोति यः वृषभः शब्दरूपेण परिकल्पितः परावाक्तत्वेन गृहीतः उपासितः एवं भूतः शब्दः तावत् शब्दं करोति इत्यस्य अर्थः शाब्दिकीं सृष्टिं करोति तर्हि शाब्दिकीं सृष्टिं करोति इति कृत्वा अवश्यं तावद् आगच्छति यत् शब्दात् वीचितरङ्गन्यायेन तत्र शाब्दिकी तावत् सृष्टिः भवति तर्हि एवं रीत्या तावत् शब्दात् शब्दान्तरं
तावत् जायते, तरी अनेके तत्तद्ध्वनि उपाधि विशिष्टाः लोके व्यवहृताः व्यवहार योग्याः शब्दाः तावत् प्रचलन्ति, जेन लोकानां व्यवहारः प्रचलति, व्यवहारिकी तावत् सत्ता आगच्छति। तदर्थमेव भर्तृहरिः कथयति, नसोस्ति प्रत्ययो लोके यः शब्दानुगमादृते, अनुविद्धिमिव ज्ञानं सर्वं शब्देन भासते, स च शब्दः अयमेव प्रसमस्वरूपा अयमेव शब्दः येन शब्देन सर्वं सर्वं जगत् भासते इति। व्यवहाररूपेण तावत् प्रतिभासते, व्यवहारेण तावत् आगच्छति। एवं धिया एवं रीत्या तत्र शब्दतः तावत् शाब्दिकी सृष्टिः आगच्छति। तर्हि एवं भूतेन महता देवेन सह महोदेवो मर्त्यान् आविवेश, महोदेवो इत्यस्य तात्पर्यं महान् देवः, अयं शब्दः महान् वर्तते इति। एवं भूतेन महता देवेन शब्देन शब्दतत्त्वेन सह अस्माकं सारूप्यं साक्षात्कारः यथा स्यात् तदर्थं तावत् अवश्यं व्याकरण विद्या अध्येतव्या। यस्य अध्ययनम् इदानीं वयं कुर्मः सा एव व्याकरण विद्या, तस्याः विद्यायाः अभ्यासः अवश्यं तावदस्माभिः करणीयः, येन तपसा अभ्यासेन तस्य तावद् साम्यं तेन सह साम्यं तस्य ज्ञानं तेन सह साक्षात्कारः मोक्षाधिगमः संसारनिवृत्तिः अज्ञाननिवृत्तिरेव मोक्षः, तस्य मोक्षस्य अधिगमः तावत् प्राप्तः स्यात् इति रीत्या तावद् अस्माकं वैयाकरणानां सिद्धान्ते तत्र शाब्दिकी तावत् सृष्टिः तावत् कृता विद्यते। किञ्च इयं सृष्टिः वागेव विश्वाभूतानि जग्गे यतो वा इमानि भूतानि जायन्ते, एवं यतः यस्मात् ब्रह्मणः, इमानि भूतानि जायन्ते यस्मात् ब्रह्मणः इति शब्देन तत्र शब्दब्रह्मणः अस्माभिः अङ्गीक्रियते। तस्यैव उपादानत्वम् अभिन्ननिमित्तोपादानत्वं तस्यैव ब्रह्मणः अस्माभिः परिकल्पते। एवं रीत्या यतो वा इमानि भूतानि जायन्ते भूतानि पदेन भूतेन तावत् सत्तावन्तः यावन्तः अपि पदार्थाः तावन्तः सर्वेपि पदार्थाः गृहीतव्याः। तर्हि शाब्दिकी व्यवहारिकी या सृष्टिः विद्यते सा सृष्टिः सत्तावती, सर्वापि सत्तावती, सत्तापदेन तत्र अखण्डा सत्ता नाङ्गीक्रियते, अस्तित्वरूपा व्यवहारिकसत्तारूपा व्यवहारिकीं सत्तामाश्रित्य या सृष्टिः विद्यते सत्तावती, या सृष्टिः व्यवहारिकी सत्तावती, तस्याः तत्र निर्गमनं तस्मात् ब्रह्मणः भवति इति धिया। तत्र श्रुतिः तत्र अस्मान् प्रमाणयति, श्रुत्या च अस्माभिः अवगम्यते एवं भूतं शब्दतत्त्वं तत्र अभिन्ननिमित्तोपादानकारणीभूतं तत्त्वं, यस्य उल्लेखः वारं वारं तावत् भर्तृहरिः नागेशः कौण्डभट्टश्च तावत् करोति, यस्य उल्लेखं बहुधा अस्माभिः उक्तं, प्रतिपाद्यते च अनादिनिधनं ब्रह्म शब्दतत्त्वं यदक्षरं विवर्तते अर्थभावेन प्रक्रिया जगतो यतः इत्यादि रीत्या तत्र सर्वं तैः तत्र प्रतिपादितं। पुनः तत्र शब्दात् शब्दब्रह्मणः या सृष्टिः भवति सा सृष्टिः विवर्तभूता परिणामभूता वा इत्यस्मिन् विषयेपि अस्माभिः तावत् ध्यानं देयं, यतोहि अस्माकम् आचार्यः एकत्र वदति विवर्तते अर्थभावेन प्रक्रिया जगतो यतः, पुनः अग्रे तावत् तैरेव उच्यते शब्दस्य परिणामोऽयम् इत्याम्नायो विदो विदुः, छन्दोभ्यः एवं प्रथमम् एतद् विश्वं व्यवर्तत,
तरी शब्दस्य परिणामोयम् इत्याम् नायो विदो विदुः छन्दोभ्यः एव प्रथमं विश्वमेतत् व्यवर्तत इति अस्माकमेव आचार्यः वदति। तर्हि एकत्र परिणामवादः आगच्छति, एकत्र विवर्तवादः आगच्छति। तर्हि विवर्तपरिणामयोः सृष्टिप्रसङ्गे कः पक्षः अस्माकं वर्तते, कः पक्षः पूर्वपक्षत्वेन तावदागतः इत्यस्मिन् विषयेपि विचाराः अस्माभिः क्रियन्ते। तत्र विवर्तवादः यः भर्तृहरिणा उपस्थापितः स एव अस्माकं राद्धान्तः सिद्धान्तः। तत्र विवर्तस्य स्वरूपं निगदितं, स्वरूपादप्रच्युतस्य भेदानुकारेण आसत्य अविभक्त रूपो अन्य रूपोपग्राहिता विवर्तः इति भर्तृहरिणा एव एतत् स्वरूपं प्रतिपादितं। अतात्विको अन्यथा प्रथा विवर्त्यदूरितः, सतात्विको अन्यथा प्रथा परिणाम इत्यदूरितः इति परिणाम विवर्तयोः स्वरूपं तावद् आगतं। तर्हि विवर्ते तावत् अतात्विकं भवति, परिणामे यस्मात् परिणामः भवति सः तात्विकः भवति, व्यवहारिकः भवति इति विवर्तपरिणामयोर्भेदः। यथा रज्जुर्गवतित्यत्र रज्जु तावद् विवर्तते रज्जुः सर्पाकारेण सर्परूपेण, तर्हि यः विवर्तः सर्पः स तावत् अतात्विकः वास्तविकः नास्ति। किन्तु दुग्धेन यस्य दध्नः तावत् परिणामः, यच्च दधि परिणमते दुग्धद्वारा, तस्य दध्नः तावत् तात्विकत्वं तावद् वर्तते, अतात्विकत्वं नास्ति। अतः सतात्विकः अन्यथा तावत् प्रतीयमानः, इदं दुग्धं तात्विकं सत् तात्विकं तावत् दधित्वेन प्रतीयमानम्, एतावता परिणामभूतं तावत् रूपं लभते इति भर्तृहरिः अस्माकम् आचार्यः एव तावत् प्रतिपादयति। यत् शब्दस्य परिणामोऽयं समस्तमपि इदं जगत् शब्दस्य परिणामभूतं, कथं भूतस्य शब्दस्य विवेचनम् अस्माभिः कृतं, यस्य शब्दस्य इदं परिणामभूतं। यतोहि चतस्रः वाचः सन्ति परा पश्यन्ति मध्यमा वैखरी, परायाः अस्थूलं रूपं पश्यन्ति इति, पश्यन्त्यः स्थूलं रूपं मध्यमा इति, मध्यमायाः अत्यन्तम् अस्थूलं रूपं वैखरी इति, इति एष क्रमः वर्तते। तर्हि परा पश्यन्ति मध्यमा वैखर्याः चतस्रः वाचः व्याकरणे प्रसिद्धाः सन्ति, तासु प्रसिद्धासु वाक्षु या परा वाक् विद्यते तस्याः वाचः व्याकरणे तावत् न प्रयोगः। तत्र विभागः काल्पनिकोऽपि विभागः तावत् कर्तुम् अशक्यः, सर्वथा तावत् अस्पन्दशून्या सा वाक् वर्तते इति समाधिगम्य ऋषीणां समाधिगम्य ऋषिभिः तावत् समाधिना तावत् अनुभूयते तत्तत्त्वं। किन्तु सा एव वाक् यदा पश्यन्ती रूपं लभते तदा ऋषिः पश्यन्ती रूपायां परायां पश्यति शब्दम् अर्थं भिन्नं भिन्नं तावत् द्विविधं द्वैविध्यं तावत् पश्यति, तस्मादेव एतस्याः वाचानां पश्यन्ति इति। पुनश्च तावत् सा एव पश्यन्ति ततोपि तावद् स्थूलतमां रूपं लभते तदा सा पश्यन्ति तावत् अस्थूलतमां रूपां प्राप्य मध्यमा संज्ञां लभते इति कृत्वा तस्यां मध्यमायां तत्र अस्फोटः तावत् आगच्छति, मध्यमा नादेन
अभिव्यंग्य मध्यमायां कृतो नाद मध्यमायां यह नाद समागत साएव मध्यमा स्फोट व्याकरणे प्रयोग विषय मध्यमाया कृतो नाद स्फोट व्यंजक उच्यते अस्फोट व्यंजक का मध्यमायां यह नाद तरी मध्यमायां पाची यह ध्वनि आगच्छति तेन ध्वनिना यह अभिव्यज्यते सैव स्फोटः व्याकरणस्य व्यवहार विषयः एवं विखरे आकाशदेशे यह सर्वथा आगच्छति परस्रवण गोचरीभूता आकाशदेशे समागता परस्रवण गोचरीभूता या वाक् सा वैखरी वागुच्यते अत्यन्तं तावद् अस्थूलतमा तमातितमा सा वाग् वर्तते इति परस्रवण गोचरीभूता सा वाग् वर्तते इति कृत्वा चतस्रः तावद् वाचः सन्ति तर्हि प्रथमा या वाक् वर्तते परावाक् सा एव वाक् ब्रह्मरूपत्वं लभते तस्मादेव वाचः इदं जगत् परिणाम भूतं वर्तते इति भर्ति हरि ही तावत् प्रतिपादयति शब्दस्य परिणामोयम् किंतु अस्ति किम् अस्माकं सिद्धान्तः आहोषित अन्येषां सिद्धान्तः तदा स्वयमेव भर्ति हरि कथयति नास्ति अस्माकं सिद्धान्तः इति आम्नाय विदुः तावत् वदन्ति नास्माभिरुच्यते यत् शब्दस्य इदं जगत् परिणाम भूतं परावाक् तत्त्वस्य इदं जगत् परिणाम भूतं नास्माभिः उच्यते किंतु जे आम्नाय वेत्तारः सन्ति आम्नाय विज्ञाः सन्ति केचन ते एव एवं वदन्ति तस्मात् अवश्यम् इदम् अस्माभिः विज्ञेयं यद् अस्माकम् अयं सिद्धान्तः न वर्तते इति किञ्च छन्दोभ्यः एव प्रथमम् एतद् विश्वं व्यवर्तत तर्हि आम्नाय वेत्तारः एवं वदन्ति इदं विश्वं व्यवहारिक सत्ता सत्तात्वं लभते छन्दोभ्यः एव सर्वप्रथमं शाब्दिकं इदं विश्वं घटपटाद्यर्थात्मकं च इदं विश्वं व्यवहार रूपेण तावत् प्रवर्तते छन्दोभ्यः व्यवर्ततिति एवं रीत्या यद् व्यवर्तत इदं विश्वं परिणामभूतं तादृशस्य वेदात्मकस्य शब्दस्यति यदुक्तं तत्तु वैदिकाः वदन्ति वेदविज्ञाः वदन्ति आम्नाय विज्ञाः वदन्ति शब्दविदः तावन्न वदन्ति एवं रीत्या इदं निश्चितं जातं यत् अस्माकं सिद्धान्तः परिणामवादः अस्माकं सिद्धान्तः न वर्तते अस्ति अस्माकं सिद्धान्तः तावद् विवर्तवादः तर्हि विवर्तपरिणामयोर्मध्ये विवर्तवादः इति निश्चितः जातः इति अस्माकं शाब्दिकानां शब्दविदाम् अस्माकं सिद्धान्तः विवर्तवादः न तु परिणामवादः एवं रीत्या तत्र सृष्टेः यानि यानि मूलतत्त्वानि यन् यन् मूलतत्त्वं तत्र प्रपञ्चितम् अस्माकं शास्त्रे तत्सर्वमपि अत्र यथाक्रमम् अध्यापितम् अध्ययनाध्यापनपरम्परायां सर्वम् अनुभूतं कथं तावत् शाब्दिकी सृष्टिः भवति इत्यस्मिन् विषये एवं रीत्या तत्र शब्दस्य स्वरूपं मूलभूतस्य शब्दस्य कारणत्वं तत्रापि शब्दप्रपञ्चयोर्मध्ये यः सम्बन्धः तावत् प्रतिभासते सः सम्बन्धोऽपि वास्तविकः नास्ति सः सम्बन्धः तादात्म्याध्यः सः यत् तादात्म्यं वर्तते तत् तादात्म्यमपि अध्यसितं परिकल्पितम् अध्यासभूतः संसर्गः वास्तविकः नास्ति यथा वेदान्ती कथयति दृग्दर्शयोर्सम्बन्धः काल्पनिकः न वास्तविकः तथैव अस्माकमपि तत्र प्रपंच मूल शब्दयोर मध्ये यः तावत् संसर्गः जेन संसर्गेण तावत् अयं इदं दृश्यं तावत् सर्वं आगच्छति तत् सर्वं तावत् मिथ्याभूतं
वास्तविकं नास्तिति कृत्वा तत्र निश्चितं इदं जातं यत् अस्फोट रूपं यतः सर्वं जगदेतद् विवर्तते यत् प्रतिज्ञातं कौंडभट्टेन तस्याः प्रतिज्ञायाः तत्र अस्माभिः ज्ञानं अध्ययनम् अध्यापनं च अस्माभिः कृतं मन्नेहं सर्वेषां महान् लाभः संजातः भवद्भिः सर्वैरपि लाभः अस्यां कक्षायां प्राप्तः लाभान्विताः भवन्तः सर्वे भवेयुः इति आशासे इत्युक्त्वा सर्वेभ्यः धन्यवादं प्रदाय धन्यवादं च उक्त्वा अहं विरमामि धन्यवादाः।